अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। व्याकरण अध्ययनस्य प्रयोजनम् इति विषयम् अग्रे चलति। वयम् 11 कारिकातः आरभ्य व्याकरण अध्ययनस्य प्रयोजनानां विषये अस्माकं चर्चा चलति। तर्हि तत्र भिन्नभिन्नविषयाः तत्र आगताः। तर्हि इदानीं वयम् 18तमकारिका इदानीम् अत्र समाप्ता। प्रत्यस्तमितभेदायाः यद्वाचो रूपमुत्तमं यदस्मिन्नेव तमसि ज्योति शुद्धं विवर्तते इति पर्यन्तम् अस्माकं कारिकाः समाप्ताः। तदनन्तरम् इदानीम् अग्रे गच्छामः वयं। तत्र अग्रिमा कारिका अस्ति, अहं पठामि, भवन्तः अपि अनुपठन्तु, तदनन्तरं तस्य विवरणं करिष्यामि। वैकृतं समतिक्रान्ता वैकृतं समतिक्रान्ता मूर्तिव्यापारदर्शनम् व्यतीत्यालोकतमसि प्रकाशं यमुपासते पुनरेकवारं। वैकृतं समतिक्रान्ता मूर्तिव्यापारदर्शनम् व्यतीत्यालोकतमसि प्रकाशं यमुपासते शीघ्रातिशीघ्रं मैकं म्यूट् कुर्वन्तु सर्वे, कुतश्चित् बहु ध्वनिः आयाति। अस्तु, रैट्। वैकृतं समतिक्रान्ता मूर्तिव्यापारदर्शनं व्यतीत्य आलोकतमसि प्रकाशं यमुपासते इति कारिका। तत्र एवमस्ति, प्रत्यस्तमितभेदायाः यद्वाजो रूपमुत्तमं यदस्मिन्नेव तमसि ज्योतिशुद्धं विवर्तते इति वयं पूर्वं पठितवन्तः। शुद्धं ज्योतिः अस्मिन् तमसि विवर्तते इति अर्थात् ज्योतिरेव वस्तुतः, परन्तु तमसि किं भवति, तत्र अस्मिन् तमसि अन्धकारे आच्छादितं भवति सा ज्योतिः इति वयं गतवर्गे वयं दृष्टवन्तः। तावत्पर्यन्तम् अस्माकं चर्चा जाता। तदनन्तरं पुनः इदानीं तमेव विषयम् अत्र वयं जानीमः। शब्दस्य यदा स्फोटः इति शब्दः, तस्य तं शब्दं अभिव्यञ्जयितुम् एकनिमेषः, तं शब्दम् अभिव्यञ्जयितुं वयं ध्वनिम् आश्रयामः। तत्र तस्मिन् विषये इदानीं तदेव, तत्रापि ध्वनि द्विधा भवति, प्राकृतध्वनिः इति अनन्तरं वैकृतध्वनिः इति। तर्हि एतस्मिन् प्राकृत वैकृतध्वनिभिन्नं स्फोटं व्यवस्थापयन्
पूर्वोक्तमेव रूपं स्पष्टयति। पूर्वोक्तमेव रूपम् इत्युक्ते तस्य आशयः पूर्वोक्तं ज्योतिः इति। पूर्वं तद् ज्योतिविषयकम् अस्माभिः उक्तमासीत्। तदेव पुनः इदानीं वैकृतं प्राकृतवैकृतध्वनिभिन्नम्, अर्थात् ध्वनि प्राकृतध्वनिरपि अस्ति वैकृतध्वनिरपि अस्ति। एतद् भिन्नं, तस्मात् भिन्नं स्फोटं व्यवस्थापयति आचार्यः अस्यां कारिकायां। तर्हि तत्र एकया दृष्ट्या व्याकरण अध्ययनप्रयोजनमेव अस्ति। अनन्तरम् एतस्य किं वदामः, स्फोटविषयकचिन्तनं तु अग्रे भवत्येव, तस् विशेषतया तत्र प्रतिपादयति। परन्तु तत्र व्याकरण अध्ययनप्रयोजनरूपेण किञ्चित् अत्र प्रतिपादयति। अर्थात् विशिष्य स्फोटरूपं विवरणं तु अग्रे भवति, तत्तु भिन्नः विषयः अग्रे अग्रे भविष्यति। केवलम् एक अध्ययनप्रयोजनम् इति विषये अत्र एक किं वदामः वयं किञ्चित् प्रतिपादयति अत्र इत्यर्थः। तत्र एवमस्ति, एकवारं वयम् अन्वयं पश्यामः, तदनन्तरं पुनः अग्रे गच्छामः। तत्र पदच्छेदः तु वैकृतं समधिक्रान्ता मूर्तिव्यापारदर्शनं व्यतीत्य आलोकतमसी प्रकाशं यम् उपासते इति तस्य पदच्छेदः। पुनः अन्वयप्रकारं वयं पश्यामः। अन्वये कथं भवति इति इदानीं पश्यामः। तत्र वैकृतं नाम, वैकृतम् इत्यस्य अत्र वस्तुतः तत्र अस्ति, तत्र भवतां व्याख्यानं पश्यतु। ध्वनिः द्विविधः, प्राकृतः वैकृतश्च इति। ध्वनिः द्विधा भवति, प्राकृतः वैकृतः च इति। तत्र वैकृतं नाम तद् मायाजनितमिति। तत्र वस्तुतः उभयमपि अत्र भवति। अर्थात् किञ्चित् व्याकरणदृष्ट्या अपि अत्र प्रतिपादयति, किञ्चित् वेदान्तदृष्ट्या अपि प्रतिपादयति। वैकृतम् इत्युक्ते यदा ध्वनिविषयः चेत् वैकृतध्वनिः इति भवति। तदनन्तरं पुनः यदा वयं वैकृतमिति वेदान्तदर्शनादिप्रकारेण वयं पश्यामः चेत् वैकृतम् इत्युक्ते मायया उद्भूतम् इत्यर्थः। तर्हि प्रथमं व्याकरण एतत् पार्श्वे स्थापयित्वा एतस्य वेदान्तदर्शनदृष्ट्या वयं पश्यामः। तत्र वैकृतम् इति तस्य आशयः मायाजनितं, मायया उद्भूतम् इत्यादि तत्र अर्थः भवति। तर्हि तत्र मूर्तिव्यापारदर्शनं, मूर्ति इत्युक्ते प्रपञ्चे यद् विद्यते तत्सर्वं वस्तुविशेषः मूर्ति इति। अनन्तरं पुनः व्यापारः इति प्रपञ्चे याः क्रियाः भवन्ति ताः इति। तर्हि मूर्ति इत्युक्ते प्रपञ्चे ये पदार्थाः भवन्ति ते, अनन्तरं तस्य प्रवृत्तयः इति व्यापारः इति। मूर्तीनां तदनन्तरं पुनः प्रपञ्चस्य च उभयमपि अस्ति। प्रपञ्चस्य तथा तत्र वर्तमानानां व्यापाराणां दर्शनम् इति। मूर्तिव्यापारदर्शनं समतिक्रान्ताः इति अग्रिमं पदम्। समतिक्रान्ताः इत्युक्ते यदा ये तस्य अतिक्रमणं कृतवन्तः इति। अतिक्रमणं कृतवन्तः इत्युक्ते किं वदामः, तत्र यत्किमपि मायया विवर्तरूपेण दृश्यते तद् वस्तुतः सत्यं नास्ति इति ज्ञात्वा अग्रे ये गच्छन्ति ते समतिक्रान्ताः इत्यर्थः। इत्युक्ते अत्र मायया यत्किमपि मूर्ते देशस्य वा व्यापारस्य, अर्थात् मूर्तेः इत्युक्ते देशस्य, व्यापारस्य इत्युक्ते क्रियाया दर्शनम्, अनुभवम्, अर्थात् देशकालभेदम् इति विचारः। तर्हि देशकालादि ये विषयाः भवन्ति ते विषयाः यैः अतिक्रान्ताः,
अर्थात् ततोपि उपरि गतवन्तः इति तत्र आशयः। अर्थात् तत्र वस्तुतः स्फोटात्मा इति वयं वक्तुं शक्नुमः। योगिनः एव तत्र प्राप्तुं शक्नुवन्ति, तद् सामान्यजनानां विषयः नास्ति। अर्थात् एतादृश माया अस्ति अथवा यः भ्रमः अस्ति ततः यद् विवर्तमस्ति ततः बहिरागमनम् इति सामान्यजनानां कार्यं नास्ति। तदर्थं वस्तुतः विशेष किं वदामः विशेष तस्य कृते विशेषप्रयत्नः अथवा तद् सर्वेषां न भवति। तर्हि तादृश समधिक्रान्ताः इति समधिक्रान्ताः योगिनः इति तत्र नास्ति, तदस्माभिः अध्याहर्तव्यं। तर्हि तत्र किं वदामः वैकृतं मूर्तिव्यापारदर्शनं समधिक्रान्ताः योगिनः आलोकतमसी इति। आलोकतमसी व्यतीत्य इत्युक्ते आलोकः नाम प्रकाशः ज्ञानम् अनन्तरं अपरं तु तमसी इति तमः तमसी इति तत्र वस्तुतः द्विवचनप्रयोगः आलोकश्च तमः च किम् आलोकतमसी इति आलोकतमसी इति। आलोकः इति प्रकाशः इत्युक्ते ज्ञानम् इत्यर्थः। अनन्तरं तमसी इत्युक्ते अन्धकारः इत्यर्थः। अन्धकारः इति अत्र किं वदामः वयं तत्र अज्ञानम् इत्यर्थः। तर्हि अज्ञानम् इत्यर्थः। तर्हि आलोकतमसी प्रकाशश्च तथा अन्धकारश्च ज्ञानं च अज्ञानं च व्यतीत्य इत्युक्ते उल्लङ्घ्य इत्यर्थः। अर्थात् ते कीदृशाः भवन्ति समधिक्रान्ताः योगिनः ते आलोकतमसि ज्ञानम् अज्ञानं च उल्लङ्घ्य। कारणं यदा योगावस्था यदा शब्दं प्राप्नोति तत्र किं नास्ति, तत्र ज्ञानमपि नास्ति अज्ञानमपि नास्ति। तावत् पर्यन्तं ताम् अवस्थापर्यन्तं गमनकाले ज्ञानं भवति। तदनन्तरम् एकवारं सायुज्यं प्राप्नोति, शब्दब्रह्म साक्षात्कारं प्राप्नोति, तत्र तु किं नास्ति, ज्ञानमपि नास्ति तत्र अज्ञानमपि नास्ति। कारणं पुनः ज्ञानम् इति भिन्नं भवति खलु। अर्थात् एकत्वं तत्र प्राप्नोति तर्हि पुनः किं न भवति, तत्र ज्ञानं वा अज्ञानं वा न भवति इति वेदान्ततत्त्वं। तत् सामान्यं तत्र प्रतिपादितमस्ति। अर्थात् तत्र पुनः भेदः नास्ति, ज्ञानस्य वा अज्ञानस्य वा प्रकाशः वा अथवा एवं किमपि नास्ति तस्याम् अवस्थायां। तर्हि आलोकतमसी व्यतीत्य किं भवति, यं प्रकाशम् उपासते इति। यं प्रकाशम् उपासते इत्युक्ते तत्र कं प्रकाशम् उपासते, तत्र एकनिमेषः, ब्रह्मस्वरूपम् इत्यर्थः। यम् इत्युक्ते यत् ब्रह्मस्वरूपं किमस्ति, प्रकाशं नाम ज्ञानम् उपासते तत् तावत्पर्यन्तम् अस्ति। यत् यं प्रकाशम् उपासते इति पर्यन्तम् अस्ति। अर्थात् प्रकाशम् उपासते अर्थात् यस्य प्रकाशस्य अथवा यस्य ब्रह्मणः उपासते इत्युक्ते ते जानन्ति इत्यर्थः। अर्थात् प्रकाशमिति स्फोटाख्यं समुपासते जानन्ति इत्यर्थः। तत्र एवमस्ति, पश्यतु वयं सर्वदा यदा अहम् इतः पूर्वमपि उक्तवान् भवन्तम्, अर्थात् यत्र यदा ब्रह्मज्ञानं नाम कथं भवति, वयं पूर्वमेव अहम् उक्तवान्, तद् यदा लैट् वयं स्थापयामः तर्हि अन्धकारः कदा नश्यति, प्रकाशः कदा उद्भवति इति वयं वक्तुं न शक्नुमः। तस्य मध्ये कियान् कालः अस्ति तद् वस्तुतः वक्तुं वयं न शक्नुमः। प्रकाशते तदा अन्धकारः नश्यति इति भवति।
तत्र वस्तुतः तदा एकवारं यदा तत् ज्ञानं प्राप्नोति तत् केवलं योगिनामेव भवति, सर्वेषां न भवति। यदा वयम् आजीवनं वेदान्तं शृणुमः, बहवः जनाः सद्य अहं जानामि ते आजीवनकालम् उपविश्य वेदान्तं शृण्वन्ति। बहवः सन्ति तादृशजनाः। आजीवनं कस्यापि गुरोः समीपं वा भवति अथवा कोऽपि महाराज भवति अथवा भिन्नभिन्नव्याख्यातारः भवन्ति। बहवः लोके एतादृशप्रवाचकाः भवन्ति, वयं शृणुमः। वस्तुतः श्रवणकाले महान् आनन्दः भवति, परन्तु वस्तुतः एतद् अनुभवः इति तद् सामान्यं नास्ति, तद् असामान्यं कार्यं। तद् भगवदनुग्रहेण भवति, तद् सर्वेषां न भवति, तद् सर्वेषां न भवति। तद् केवलं श्रोतुं शक्यते। श्रवणसंस्कारः भवति, श्रवणसंस्कारः भवति, तद् दोषाय न भवति। यदा कस्यापि शृणोति वेदान्ततत्त्वानि इति दोषाय न भवति, परन्तु तेन ज्ञानं प्राप्नोति इति नास्ति, तादृशं ज्ञानं प्राप्नोति इति नास्ति। तद् केचन योगिनः एव प्राप्नुवन्ति। कीदृशाः? वैकृतं मूर्तिव्यापारदर्शनं समतिक्रान्ताः इति उक्तं। तेषां कृते किञ्चित् क्वालिटी अस्ति। तत् किमस्ति? तद् माया यदस्ति ततः बहिरागतवन्तः, अतिक्रान्तवन्तः, अतिक्रमितवन्तः, ते वस्तुतः तद् प्राप्तुं शक्नुवन्ति। अर्थात् वैकृतं समतिक्रान्ता मूर्तिव्यापारदर्शनम् अनन्तरम् आलोकतमसी व्यतीत्य प्रकाशं यं प्रकाशं समुपासते जानन्ति ते वस्तुतः यं प्रकाश ब्रह्माख्यं प्रकाशं जानन्ति इत्यर्थः। तत्र स्फोटाख्यम् इति, तत्र अस्माकं शब्दब्रह्म इति, शब्दब्रह्मणः वयं स्फोटः इति वदामः। तस्फोटम् अवगच्छति इत्यर्थः। समुपासते इत्युक्ते जानन्ति इत्यर्थः। कः जानन्ति? योगिनः जानन्ति। ते वस्तुतः ज्ञान अज्ञानस्यापि उल्लङ्घनं कृत्वा तत् परमं ज्ञानं, परमं प्रकाशं ते जानन्ति। परमप्रकाशं नाम ब्रह्मसायुज्यम् इत्यर्थः। परमप्रकाशं ते जानन्ति। वस्तुतः ते जानन्ति इति वदति खलु, तदपि वस्तुतः अस्माकं लौकिकभाषायाम् अस्ति। यदा एकवारं ब्रह्मसाक्षात्कारः इति भवति तत्र ते अपि न सन्ति, जानन्ति इति अपि न सन्ति। तत्र ज्ञानस्यापि नाशः, अज्ञानस्यापि नाशः। तत्र ज्ञानमपि नास्ति, अज्ञानमपि नास्ति। किमस्ति? ज्ञानं यद् भवति तद् वस्तुतः एकत्वात् भिन्नं भवति। कारण ज्ञानमिति करणं भवति खलु। ज्ञानेन पश्यति इति चेत् ज्ञानमिति करणं भवति। यदा एकवारं सायुज्यं प्राप्नोति तस्य किं करणं, तस्य किं ज्ञानं, किमपि नास्ति इत्यर्थः। तद् सा अवस्था भवति। तत् प्राप्नोति, अन्ततः गत्वा तत्र किं करणीयम् अस्माभिः? तत्र तस्य अत्र व्याकरणाध्ययनेन सह किमस्ति? एतत् ज्ञानं व्याकरणाध्ययनेन तद् व्याकरणाध्ययनेन लभ्यते इति अस्माभिः अत्र योजनीयम्। अर्थात् वाक्यपदीयकारस्य प्रकाशम् उपासते इति पर्यन्तं श्लोकः। तेन सह अस्माभिः किं प्राप्तं, किं योजनीयं भवति? तत् ज्ञानं व्याकरण अध्ययनेन लभ्यते इति भवति। तर्हि वस्तुतः किं भवति? पूर्ण अन्वयः भवति। कथं? पुनरेकवारम् अहम् अन्वयं वदामि। वैकृतं मूर्तिव्यापारदर्शनं समतिक्रान्तः, अनन्तरं कंसे योगिनः आलोकतमसी व्यतीत्य स्थितम् इति करणीयम् अस्माभिः। ब्राकेट् मध्ये करणीयं। कंसे स्थितं यं प्रकाशम् उपासते इति तावत्पर्यन्तम् अस्ति। तदनन्तरं तत् व्याकरणाध्ययनेन लभ्यते इति आशयः तत्र एवमस्ति। तर्हि तत्र एवमस्ति, तत्र शब्दतत्त्वम् इति अस्ति। शब्दतत्त्वम् इत्युक्ते प्रकृति भवति। प्रपञ्चे वयं यत्किमपि ये केऽपि पदार्थाः भवन्ति ते सर्वे वस्तुतः विकृतिः अस्ति। कस्य विकृतिः अस्ति? शब्दतत्त्वस्य विकृतिः अस्ति, विकारः अस्ति। विकृति वस्तुतः माया अस्ति। तत्पूर्वम् अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन। तर्हि विकृति वस्तुतः माया अस्ति। तत्र किमस्ति?
विवर्त सिद्धांतानुसारं प्रापंचिक ज्ञानं वस्तुतः मायाजन्यमस्ति। एतदपि वयं पूर्वमेव पठितवन्तः। किमस्ति? विवर्त सिद्धान्तः अस्ति। विवर्त सिद्धान्तं वयं जानीमः, वयं पूर्वमपि पठितवन्तः। यदा रज्जु सर्प विषयः, रज्जोः सर्पत्वज्ञानं नाम विवर्त सिद्धान्तस्य प्रसिद्धम् उदाहरणं। तर्हि विवर्त सिद्धान्तानुसारं प्रपञ्चः पूर्णतः किमस्ति? वैकृतमस्ति, मायाजन्यमस्ति, मायाजन्यमस्ति। तेन तदेव वस्तुतः तत्र वैकृतं मूर्तिव्यापारदर्शनं समतिक्रान्ताः इत्यस्य आशयः। तर्हि सर्वेषामपि वस्तुतः यत्किमपि विवर्तज्ञानं दृश्यते तत्सर्वं वस्तुतः अयथार्थः, तद् यथार्थज्ञानं नास्ति, सर्वम् अयथार्थज्ञानमस्ति, तद् वस्तुतः सत्यं नास्ति इत्यर्थः। तर्हि एक विषयः तत्र आलोकतमसी इति व्यतीत्य इति अपि अहम् उक्तवान्। यस्य ब्रह्मसाक्षात्कारः भवति सः केवलम् अज्ञानस्य उपरि इति नास्ति, ज्ञानस्यापि उपरि अस्ति। अर्थात् यत्र यस्य ब्रह्मज्ञानप्राप्तिः भवति सः ज्ञानस्यापि उपरि भवति, अज्ञानस्यापि उपरि भवति। वयं सामान्यतः चिन्तयामः यस्य ब्रह्मज्ञानप्राप्तिः अभवत् इत्युक्ते सः पूर्णम् अज्ञानं नष्टि प्राकृतध्वनिः इत्युक्ते तस्य आशयः कः? प्राकृतध्वनिः इत्युक्ते स्फोटस्य अभिव्यञ्जकः इत्यर्थः। स्फोटस्य अभिव्यञ्जकः अर्थात् स्फोटस्य इदानीं पश्यतु कथम् इत्युक्ते भवतां सर्वेषां मनसि कोऽपि आशयः अस्ति, कोऽपि आशयः अस्ति, आवश्यकं भवति, सत्यं खलु? अर्थात् किमपि एकः उपायः सङ्केतः अपेक्षितः भवति। अन्यथा मम अन्तरङ्गे यः विचारः भवति तं विचारम् अहं कथं सङ्क्रमणं करिष्यामि? सङ्क्रमणस्य कस्यचित् सङ्क्रमणार्थं कश्चन उपायः अपेक्षितः। यदा उदाहरणाय इदानीं वयं वाक्यानि वदामः। भवन्तः अ अ इति लिखन्ति। अतः मलयाळभाषायां मलयाळलिप्यां किञ्चित् भिन्नम् अ इति लिखन्ति। तत् सर्वं वस्तुतः किमस्ति? The graphical representation of these sounds, graphical representation अस्ति with dots and lines इति। dots and lines इत्युक्ते भवन्तः बिन्दवः अनन्तरं रेखाः, बिन्दवः रेखाः तदुपयुज्य ग्राफिकली भवन्तः किं कुर्वन्ति?